देवानामसि आदित्यात्मने श्रीरुद्राय नमः दिव्यधूपमाघ्रापयामि मानोहिकं सीज्जातवेदोगामस्तमृतघटराजं दिवराजं च विश्वैर्यादोर्भे महादेव इत्यादेकादशरुद्रेभ्यो नमः दीपं दर्शयामि धूपदीपानन्तरं गणशुद्धाचमनं समर्पयामि आचमनान्तरं परिमलपुष्पाणि समर्पयामि ॐ भूद्भुवः स्वाहा ॐ अमृते अमृतोत्थवे अमृतवर्षिणि अमृतेश्वरि ब्रह्मात्मन्वद सृजता तदकामयता समात्मना पद्येयते आत्मन्नात्मन्नित्यामन्त्रयता तस्मै दशमगुं होत दशहोतो हवैनामिषः दशहोतेत्याचक्षते परोक्षेण आत्मन्नात्मन्नित्यामन्त्रयता होतो भवत वा एतगुं सप्तहोतगुं सन्तम् परोक्षप्रियाय तस्मै षष्ठगुं होत प्रत्यशृणोतो हवैनामैषः षड्ढोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयताकं होतः प्रत्यशृणोत पञ्चहोतो भवत पञ्चहोतो हवैनामैषः एतं पञ्चहोतगुं सन्तम् पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै चतुर्थगुं होत प्रत्यशृणोत् चतुर्होतो भवत चतुर्होतो हवैनामैषः एतञ्चतुर्होतगुं सन्तम् चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवा समब्रवीत दक्षते हृद्यतमः हृद्यतमः ब्रह्मणो भवति य एवं वेद पूर्णा पश्चादुत पूर्णा पुरस्तात् उन्मध्यतः पौर्णासीदिगाय देवादिसंवसन्तः ऋत्वे सुवर्चा इव तिस्सजोषाः पौर्णमासुतगाच्छोभमानाप्यायन्ते दुरितानि विश्वा पर्याप्या अनन्तरायाय सर्वस्वोत्तममहर्भवति सर्वस्य सर्वमेव तेनाप्नोति सर्वं जयते हिरण्यपात्रं मधा पूर्णं ददाति व्योसानेति एकदा ब्रह्मण उपहरते एकदैव यजमानायस्ते दधाति महो
भोग्वै बह्वश्वायै बह्वजाभिकायै व्रीह्यमायै बहुमाजतिलायै बहुहिरण्यायै बहु अस्तिकायै बहुदानपोरुजायै रयिमध्ये पुष्टिमध्ये बहुरायस्कोशायै राजास्तु ॐ पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद अपामायतनं वेद आयतनवान् भवति निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यस्तर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद त्येव तिष्ठति राजाधिराजाय प्रसह्य साहिने वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः अस्य प्रकृतिलीनस्य यः परस्व महेश्वरः आंदोलिकान् समर्पयामि समस्त राजोपचार दैवोपचार भक्त्योपचार शक्त्योपचार षोडशोपचार पूजा समर्पयामि ऋषिगणवन्दिता स्वामिन् पराक् ऋग्वेदमवधार्य श्रीगुरुभ्यो नमः हरिः ओम् दीर्घतमामामधेयो मामधेयो दीर्घतमामधेयः सर्वान् मामधेयो दीर्घतमामधेयो जुर्वान् दीर्घतमायै दीर्घतमाः मामधेयो जुर्वान् मामधेयो दशमे जुर्वान् मामधेयो जुर्वान् दशमे जुर्वान् दशमे जुर्वान् दशमे युगे युगे जुर्वान् दशमे युगे
दशमे युगे युगे दशमे दशमे युगे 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 अपामर्थमर्थमपामपामर्थै यदीनामर्थमपामपामर्थै यतीनाम् यदीनामर्थमर्थै यदीनाम् ब्रह्मा ब्रह्मा यदीनामर्थमर्थै यदीनाम् ब्रह्मा यदीनाम् ब्रह्मा ब्रह्मा यदीनाम् ब्रह्मा भवति भवति ब्रह्मा यदीनाम् ब्रह्मा भवति ब्रह्मा भवति भवति ब्रह्मा ब्रह्मा भवति सारथिः सारथिर्भवति ब्रह्मा ब्रह्मा भवति सारथिः भवति सारथिः सारथिर्भवति भवति सारथिः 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 मामधेयो जुर्वान् दशमे युगे अयम् पुरोभवस्तस्य प्राणो भौवाजनो वसन्तः प्राणाजनो गायत्रे वासन्ते गायत्रयै गायत्रम् गायत्रादुपाकुम् सुरुपाकुम् शास्त्रवृत्रिवृतो रथन्तरकम् रथन्तरात्वजिष्ठरशः प्रजापतिर्हेतया त्वया प्राणम् गृह्णामि प्रजाभ्यः हरि ओम् स्वस्ति रामगान प्रिया स्वामिन् पराक् सामवेदमवधार्य ॐ उच्चा तेजादामान्धासा दिवि सद्भूम्या ददाय उग्रं शर्मा मायिष्टावाः स्वादायिष्टाय मदायिष्टाय पवस्वासो माधाराय इन्द्राय पादायि सूताः हरि ओम् स्वस्ति आनन्देश्वरा स्वामिन् पराक् अथर्वणवेदमवधार्य कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ति तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासम् हिमवद्गिरिसंस्थितम् नीलकण्ठम् त्रिनेत्रम् च तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम् स्वस्ति परमपुरुषा स्वामिन् पराक् पुराणश्रवणमवधार्य व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः हरिः ओम् स्वस्ति पञ्चाङ्गप्रिया स्वामिन् पराक् पञ्चाङ्गश्रवणमवधार्य స్వస్తి శ్రీ విజయాభ్యుదయ శాలివాహన శకవర్షంబులు 1928 నేటి వ్యవహారిక చాంద్రమానేన శ్రీ వ్యయనామ సంవత్సరము దక్షిణాయనము వర్ష ఋతువు శ్రావణమాసము కృష్ణపక్షము సప్తమి తిథి భౌమవాసర ఘటీ విఘటికా రాత్రి 1:03 వరకు అశ్విని నక్షత్రము ఉదయం 9:46 వరకు తదుపరి భరణి నక్షత్రము గండయోగము మధ్యాహ్నం 1:23 వరకు విష్టికరణము మధ్యాహ్నం 2:06 వరకు దినప్రమాణము 12:38 అమృత యోగము తెల్లవారుజాము 4 గంటలకు భుక్తి 1-2:06 వర్జము ఉదయం 6 గంటల నుండి 7:30 గంటల వరకు పునః రాత్రి 6:51 నుండి 8:22 వరకు దుర్ముహూర్తము ఉదయం 8:18 నుండి 9:08 వరకు పునః రాత్రి 10:56 నుండి 11:42 వరకు రాహుకాలం మధ్యాహ్నం 3 నుండి 4:30 గంటల వరకు యమగండము ఉదయం 9 నుండి 10:30 గంటల వరకు గుళిక కాలం మధ్యాహ్నం 12 నుండి 1:30 గంటల వరకు ఆశ్లేష చతుర్థ చరణే కటకే రవి అశ్విని చతుర్థ చరణే మేషే చంద్ర పూర్వ ఫల్గుని తృతీయ చరణే సింహే కుజ పుష్యమి చతుర్థ చరణే కటకే బుధ స్వాతి చతుర్థ చరణే తులాయాం గురు రుజుమార్గ పుష్యమి ద్వితీయ చరణే కటకే శుక్ర ఆశ్లేష ద్వితీయ చరణే కటకే శని పూర్వాభాద్ర చతుర్థ చరణే మీనాయాం రాహు ఉత్తర ఫల్గుని ద్వితీయ చరణే కన్యాయాం కేతు స్వః బుధవారము శ్రీ శ్రీ కృష్ణ పరమాత్మ జన్మదిన మహాపర్వాష్టమి రాత్రి 11:19 వరకు భరణీ నక్షత్రము ఉదయం 8:34 వరకు తదుపరి కృత్తికా నక్షత్రము వృద్ధియోగము పగలు 10:47 వరకు బాలవకరణము మధ్యాహ్నం 12:11 వరకు అమృత యోగము తెల్లవారుజామున 5:22 దినప్రమాణం 12:38 భుక్తి 2:06 రాహుకాలం మధ్యాహ్నం 12 ఓం స్వస్తి హరి ఓం స్వస్తి
उमामहेश्वर स्वामिन् पराक् उपनिषद्वाक्यमवधार्य दमेन दान्ताः किल्बिषमवधून्वन्ति दमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानाम् दुरादर्शम् दमे सर्वम् प्रतिष्ठितम् तस्माद् परम् वदन्ति। हरि ओम् स्वस्ति। एकस्तोत्रारविन्दा स्वामिन् पराक् स्तोत्रपाठमवधार्य गुरुरेव गतिः गुरुमेव भजे। हर हर नमः पार्वतीपते हर हर महादेव। कड़यवने करुणयिना கலந்தாண்டு கொண்ட விடையவனே கடையவனே கருணையினா கலந்தாண்டு கொண்ட விடையவனே விட்டுடுதி கண்ட விரல் வேங்கையின் தோல் உடையவனே கடையவனே கருணையினால் கலந்தாண்டு கொண்ட விடையவனே விட்டுடுதி கண்ட விரல் வேங்கையின் தோல் உடையவனே மண்ணும் உத்தர கோசமங்கை கரசே சடையவனே தளர்ந்தே என்பீரான் என்னை தாங்கிக் கொள்ளே கடையவனேனை தாங்கிக் கொள்ளே விடையவனே தாங்கிக் கொள்ளே மண்ணும் உத்தர கோச மங்கை கலசே தாங்கிக் கொள்ளே சடையவனே தாங்கிக் கொள்ளே என்பிரான் என்னை தாங்கிக் கொள்ளே சடையவனே தளர்ந்தே என்பீரான் என்னை தாங்கிக் கொள்ளே ஹரஹர நம பார்வதி பதயே ஹரஹர மகாதேவ.
ತಥಾಸ್ತು ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು. भक्तजना संरक्षकम् भक्तजना संरक्षकम् कपि महेश्वरा ॐ जय जगदीश हरे. शशिवदना श्रीकरा